ఓం శ్రీ నమః నమ రంగనాథాష్టకము ఈ అష్టకాన్ని ఆదిశంకరాచార్యుల వారు మనకు అందించారు సకల పాపహారిని పుణ్యప్రదాయిని అయిన కావేరీ నది తీరాన ఆదిశేషునిపై యోగనిద్రలో ఉన్న ఆ జగన్నాథుని రూపమే ఈ శ్రీ రంగనాథుడు ఈ అష్టకాన్ని భక్తి శ్రద్ధలతో పారాయణం చేయటం వలన అన్ని కోర్కెలు నెరవేరి అంత్యమున ఆ రంగనాథుణ్ణి చేరుతామని ఫలశ్రుతి आनन्दरूपे निजबोधरूपे ब्रह्मस्वरूपे श्रुतिमूर्तिरूपे शशाङ्करूपे रमणीयरूपे श्रीरङ्गरूपे रमतां मनोमे कावेरितीरे करुणाविलोले मन्दारमूले धृतचारुकेले दैत्यान्तकालेऽखिलोकलीले श्रीरङ्गलीले रमतां मनोमे लक्ष्मीनिवासे जगतां निवासे हृत्पद्मवासे रविबिम्बवासे कृपानिवासे गुणवृन्दवासे श्रीरङ्गवासे रमतां मनोमे ब्रह्मादिवन्द्ये जगदेकवन्द्ये मुकुन्दवन्द्ये सुरनाथवन्द्ये व्यासादिवन्द्ये सनकादिवन्द्ये श्रीरङ्गवन्द्ये रमतां मनोमे ब्रह्मादिराजे गरुडादिराजे वैकुण्ठराजे सुरराजराजे त्रैलोक्यराजेऽखिलोकराजे श्रीरङ्गराजे रमतां मनोमे अमोघमुद्रे परिपूर्णनिद्रे श्रीयोगनिद्रे ससमुद्रनिद्रे श्रितैकभद्रे जगदेकनिद्रे श्रीरङ्गभद्रे रमतां मनोमे सचित्रशायी भुजगेन्द्रशायी नन्दाङ्कशायी कमलाङ्कशायी क्षीराब्धिशायी वटपत्रशायी श्रीरङ्गशायी रमतां मनोमे इदं हि रङ्गं त्यजतामिहाङ्गं पुनर्नशाङ्गं यदिशाङ्गमेति पाणौरथाङ्गं चरणेऽम्बुगाङ्गं याने विहङ्गं शयने भुजङ्गम् रङ्गनाथाष्टकं पुण्यं प्रातरुद्धाय यः पठेत् सर्वान् कामानवाप्नोति रङ्गिसायुज्यमाप्नुयात् इति श्रीमश्शङ्कराचार्यविरचितौ श्रीरङ्गनाथाष्टकं सम्पूर्णम्